अजरामरवत्प्राज्ञो विद्यामर्थञ्च चिन्तयेत्। गृहीत इव केशेषु मृत्युना धर्ममाचरेत्। अयि सनातनधर्मावलम्बिनः कर्मपरायणाः भाषाप्रेमिणः च वीक्षकाः, वार्तावल्याः एतस्मिन् अभिनवे अंके तत्र भवतः सर्वान् अभिवादये। एषः अहं गवीशद्विवेदी। सह प्रवाचकत्वेन अत्र उपस्थितः अहं मुकुलद्विवेदी अपि अभिवादये वार्तावली कार्यक्रमस्य प्राणभूतान् प्रियदर्शकान्। दर्शकाः, भवन्तः जानन्ति एव यत् दूरदर्शन समाचारेण समारब्धः एषः संस्कृतकार्यक्रमः 500 अंकान् अचिरात् एव पूर्णं करिष्यति। महाप्रमोदस्य एषः विषयः यत् दर्शकानां सततसहयोगेन एव अद्यतनः एषः 91+400तमः अंकः अस्ति प्रसार्यमाणः। तर्हि यथा क्रमम् अंकस्य आरम्भं कुर्मः सुभाषितप्रदर्शनेन। आयान्तु अवलोकयामः एतदङ्कीयं सुभाषितम्, अथ अवगच्छामः तद्भावं हिन्द्याङ्ग्लभाषाभ्याम्। सर्वद्रव्येषु विद्यैव द्रव्यमाहुरनुत्तमम् आहार्यत्वादनर्घ्यत्वादक्षयत्वाच्च सर्वदा। सब द्रव्यों में विद्या रूपी द्रव्य सर्वोत्तम है, क्योंकि इसका किसी से हरण नहीं किया जा सकता, न इसका कोई मूल्य निश्चित हो सकता है और न ही इसका कभी नाश हो सकता है। Among all substances, the substance in the form of knowledge is the supreme one, because it cannot be stolen by anyone, it has no price, and it can never be destroyed. सुमधुरं कर्णप्रियं विद्या महिम बोधकं च सुभाषितम् एतत्। विद्याधनं तु सर्वधनप्रधानं भवति एव। जीवने ज्ञानं वस्तुतः सर्वेभ्यः अनिवार्यं भवति, भवतु नाम तत् शास्त्रज्ञानम् उत लोकज्ञानम्। लोकज्ञानार्थम् एव देश विदेशेषु घटिताः नाना घटनाः वयं यथा कालम् अवलोकयामः। ताभ्यः एव घटनाभ्यः काश्चन चिताः गतसाप्ताहिकीः वार्ताः अत्र प्रस्तुमः प्रवाहि वार्ता प्रभागे। मुंबई स्थिते जियो वर्ल्ड सेंटर इत्यत्र प्रवर्तमानं वेव्स इत्याख्यं विशिष्टं चतुर्दिवसीयं सम्मेलनं। प्रधानमन्त्रिणा कृतं सम्मेलनविशेषस्य समुद्घाटनं। सम्मेलने चलच्चित्रजगतः दिग्गजाः अथ विविधदेशेभ्यः दृश्यश्रव्यसामग्री निर्मातारः कुर्वन्ति सहभागं। जनसञ्चार-मनोरञ्जनक्षेत्रयोः प्रत्येकस्मिन् पक्षे तत्र चर्चा जायते। केरलान्ध्रप्रदेशयोर् यात्राक्रमे प्रधानमन्त्री नरेन्द्र मोदी केरलराज्ये विझिञ्जम डीप वाटर पोतस्य कृतवान् उद्घाटनम्। आन्ध्रप्रदेशस्य अमरावत्यां कोटिशः रूप्यकात्मिकीनां परियोजनानामपि कृतवान् असौ समारम्भम्। राष्ट्रपति भवन स्थिते गणतंत्र मंडपे राष्ट्रपतिवर्या पद्म पुरस्कारान् प्रदत्तवती। ऐषमः सम्मानभाक्षु प्रसिद्धः भारतीय ज्ञान परंपरा संपोषकः संस्कृताचार्यः श्रीराम मन्दिरस्य प्राणप्रतिष्ठायाः मुहूर्तकर्ता च गणेश्वर शास्त्री द्रविडवर्यः पद्मश्रिया सभाजितः। देशस्य सुरक्षाक्षेत्रं सुदृढं जायमानं। फ्रांसदेशेन सह 63 कोटिरूप्यकेषु 26 राफेल मरीन इति योद्धविमानानां सहमतिः। रक्षामन्त्री राजनाथ सिंहः फ्रांसदेशस्य सशस्त्रबलमन्त्री सेबेस्टियन लेकॉर्नु इत्येषश्च सहमतिपत्रेषु हस्ताक्षराणि कृतवन्तौ। वित्तमन्त्रिपदासीना वस्तुसेवाकरस्य मानाङ्कितं संकलनं भारतीयार्थव्यवस्थायाः दृढाधारत्वेन संसूचितवती। एप्रिल मासे प्रायः 2.5 लाख कोटि रूप्यकाणां संग्रहेण सह वस्तुसेवाकरसंग्रहणे प्रतिशतं 12.5 वृद्धिः अंकितं गता। पहलगाम आतङ्क्याक्रमणस्य अनन्तरं भारतेन पाकिस्तानं विरुध्य कृतः इतोपि कठोरः पदक्षेपः। मे मासस्य 23 दिनाङ्कं यावत् पाकिस्तानदेशस्य विमानेभ्यो भारतं स्ववायवीयक्षेत्रे न दद्यात् प्रवेशानुमतिम्। अक्षय तृतीयायां समारब्धा उत्तराखण्डस्थ चतुर्धाम यात्रा। धाम्नां कपाटोद्घाटने भक्तानाम् अतिसम्मर्दः दृष्टिङ्गतः। प्रशासनेन ऐषमः तीर्थयात्रिणां सौविध्यार्थं कृता सर्वविधव्यवस्था। यूक्रेन संयुक्तराज्य अमेरिका देशयोर्मितः दुर्लभ खनिज सहमतौ हस्ताक्षराणि। तत्रैव संयुक्तराज्य अमेरिका देशः यूक्रेन देशस्य पुनर्निर्माणे कुर्यात् सहयोगम्।
केनडादेशे लिबरल पार्टी इत्यस्य दलस्य भव्यतया प्रत्यागमनं ट्रम्प बलेन मार्क कार्नी इत्यसौ महाविजयं समर्जितवान्। खालिस्तान विचारकाः तावत् पराभूताः। जगमीत सिंहस्य एनडीपी इति दलं पराजयम् अवाप्नोत्। भारतस्य विभिन्न राज्येषु वातावरणम् अस्ति परिवर्तितं। क्वचित् धूलियुतस्य झञ्झावातस्य स्थितिः, क्वचित् च वृष्टिः जायमाना। ऋतुविभागः तावत् दक्षिणवर्तेषु राज्येषु अतिवृष्टेः सञ्चेतनापरं सूचनां प्रकाशितवान्। प्रवाहि वार्ता प्रस्तुतेः समनन्तरं केन्द्रज प्रभागे एव अधुना समयः अस्ति वृत्तप्रस्तुतेः। वृत्तं च एतस्मिन् पर्याये संस्कृतात् धृतम् एव। संस्कृतम् अस्ति देवभाषा। संस्कृतं ज्ञातवतां देववद् आचरणं भवति इति कथ्यते एव। एतस्याः भाषायाः प्रचारप्रसाराय अनेके प्रकल्पाः अधिविश्वं प्रवर्तन्ते। संस्कृतप्रचाराय संस्कृतं च जनभाषां कर्तुं दिल्ल्यामपि जायमानं विशिष्टं संस्कृतसम्भाषणशिबिराभियानं। किमस्ति अस्य वैशिष्ट्यम् अवलोकयामः अत्र वृत्तविशेषे। भाषासु मुख्या मधुरा दिव्या च अस्ति संस्कृतभाषा। एषा हि योगायुर्वेद नाट्यशास्त्रादीनां विविधशास्त्राणां भाषा। एताम् एव भाषां जनभाषां कर्तुं प्रायः 40 वर्षेभ्यः कार्यरतम् अस्ति संस्कृतभारतीसङ्घटनम्। एतस्य सङ्घटनस्य दिल्ली प्रान्तेन समायोज्यमानानि 8,100 सम्भाषणशिबिराणि। 28 देशेषु संस्कृतभारत्याः कार्यमस्ति, किन्तु दिल्ली प्रान्तस्य कार्यकर्तारः एवं चिन्तितवन्तः कि एतत् तु राजधानी, सर्वेषां दृष्टिः देहल्यां भवति, किन्तु विभिन्नप्रकारकानि वाक्यानि जनानां द्वारा आगच्छन्ति। संस्कृतमेवम् अस्ति, संस्कृतं तथा अस्ति, किन्तु वास्तविकं संस्कृतं कथमस्ति यावत्पर्यन्तं वयं न दर्शयामः तावत्पर्यन्तं स्वीकृतिः न भवति। एकदृष्ट्या तु सङ्घटनशक्तिः अपि दर्शनीया संस्कृतक्षेत्रे। संस्कृतभारत्या दिल्ल्याम् एतत् महाभियानं संस्कृतप्रचाराय सङ्कल्पितम्। सङ्घटनरचनायाः अनुसारं दिल्ल्यां 30 जनपदवर्तिषु पादोन-200 नगरेषु एतानि 8,100 सम्भाषणशिबिराणि आयोज्यमानानि सन्ति। एतेषु शिबिरेषु आबालवृद्धाः सोत्साहं भागं गृह्णन्ति। विविधकेन्द्रेषु प्रवर्तमानानि एतानि शिबिराणि संस्कृतभाषया सह भारतीयसंस्कृतेः अपि प्रचारं कुर्वन्ति। सहस्रशः जनाः विविधकेन्द्रेषु संस्कृताभ्यासं कुर्वन्ति। बालाः अपि खेलक्रमे गीतसंवादादिद्वारा सहजतया संस्कृतेन भाषाभ्यासं कुर्वन्तः दृश्यन्ते। भवान् कथम् अस्ति? अहं सम्यक् अस्मि। सर्वं कुशलम्? आम् सर्वं कुशलम्। भवान् किमर्थम् अत्र आगच्छति? अहम् अत्र संस्कृतपठनार्थम् आगच्छामि। एप्रिल् मासस्य 23 दिनाङ्कात् प्रवर्तमाने एतस्मिन् अभियाने शैक्षणिक प्राशासनिक सामाजिक संस्थाः अवसरलाभं प्राप्नुवन्ति। विशेषतः मेट्रोकर्मिभ्यः अपि विशिष्टं संस्कृतसम्भाषणशिबिरम् आयोजितं, यत्र विविधसंवादान् ते अभ्यस्तवन्तः। महोदय, कार्ड मध्ये पर्याप्त धनं नास्ति, कृपया रिचार्ज करोतु। अस्तु, कृपया रिचार्ज करोतु। कति रूप्यकाणां रिचार्ज करोमि? कृपया 200 रिचार्ज करोतु। 10 दिवसात्मकस्य सम्भाषणशिबिरस्य तादृशी विशिष्टा अभिनयसंवलिता प्रशिक्षणपद्धतिः अस्ति, यया सर्वथा अज्ञः अपि जनः 10 दिवसेषु सामान्यं भाषाव्यवहारम् अभिजानीयात्। दिल्ली प्रशासनेन अपि एतस्मिन् महाभियाने सहयोगः कृतः। अथ च विविध संस्कृतविश्वविद्यालयानां स्वयंसेवी संस्थानानां सहयोगेन महायज्ञः एषः प्रवर्तमानः अस्ति। मान्यवरान् समेत्य केन्द्रीयमन्त्री मनसुख माण्डवियावर्यः अपि एतत् अभियानं प्रशंसन् संस्कृतवैशिष्ट्यं ख्यापितवान्। संस्कृत हमारी संस्कृति की आत्मा है। यह केवल एक भाषा नहीं, बल्कि भारत की वैचारिक धरोहर की संवाहक है। मुझे यह जानकर खुशी हो रही है कि संस्कृत भारती ने एक अद्भुत पहल की है,
दिल्ली के 1008 स्थानों पर संस्कृत शिविरों के आयोजन किया जा रहा है। यह केवल भाषा सिखाने का नहीं, बल्कि भारतीयता से जुड़ने का एक अनूठा अवसर है। दिल्ल्यां संस्कृतभाषा संवर्धनाय प्रवर्तमानम् एतादृशं महाभियानं सफलताम् अवाप्नुयात्। दिल्लीवासिनः संस्कृतेन व्यवहरेयुः इति लक्ष्यमादाय संस्कृतभारत्याः प्रयत्नरतानां कार्यकर्तॄणां लक्ष्यं शीघ्रं पूर्णतां गच्छेत्। अथ संस्कृतं जनभाषा पुनरपि स्यात्। अनेन एव भारतीया प्रतिष्ठा आस्माकीना च ज्ञानपरम्परा अधिविश्वं सुप्रतिष्ठिता भविष्यति। गवीषद्विवेदि विहितं वार्तावलीवृत्तं डीडी न्यूज़। जयतु संस्कृतं जयतु भारतं लसतु संस्कृतं विश्वपोषकम् मम देशो भारतं मम भाषा संस्कृतम् इत्येतानि उद्घोषवाक्यानि संस्कृतप्रचारक्रमे सर्वान् अपि भाषाप्रेमिणः ऊर्जान्वितां कुर्वन्ति। जयतात् संस्कृतं विजयताच्च भारतीया संस्कृतिः। दर्शकाः, साम्प्रतं वार्तावल्याः अग्रिमं तृतीयाख्यं प्रभागं प्रविशामः, यत्र केनचित् संस्कृतविदुषा सह भाषा संस्कृत्यादि सम्बद्धं विषयं वयम् उपस्थापयामः। एतस्मिन् अंके असौ संवादातिथिः अस्ति विविधशास्त्रनिष्णातः युव संस्कृत विद्वान् अथ काशी हिंदू विश्वविद्यालये सहाचार्यः च डॉक्टर प्रियव्रत मिश्रः। प्रियदर्शकाः नमस्काराः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः युवा विद्वान्, यः व्याकरणे अपि तथैव प्रवीणः, साहित्ये अपि वस्तुतः असौ विद्वद्वरेण्यत्वं भजते। साम्प्रतं वयं वार्तां कुर्मः तावत् डॉक्टर प्रियव्रत मिश्रेण सह। नमो नमः, स्वागतं च। नमो नमः। नमो नमः। मम प्रथमः प्रश्नः, यथा मया उक्तमेव यत् व्याकरणसाहित्ये साहित्यशास्त्रयोः वस्तुतः भवान् तत्र विशिष्टं श्रमं कृतवान्, नाम तत्र वयः अपि न्यूनमस्ति इति मन्ये अन्ये अपि प्रेरणां प्राप्नुयुः एतत् सर्वं तत्र ज्ञायम्। अहं प्रथमतः प्रष्टुकामः यत् व्याकरणसाहित्यशास्त्रयोः मध्ये यः अन्तः सम्बन्धः अस्ति तस्य वैशिष्ट्यं कथम् उपन्यस्येत् भवान् स्वानुभवपुरस्सरम्? नमो नमः। वस्तुतः व्याकरणसाहित्ययोः अविनाभावसम्बन्धो वर्तते। यतो हि विना व्याकरणं काव्यं न प्रसरति, विना काव्यं न व्याकरणस्य प्रयोजनं वर्तते। तस्मात् अनयोः तादात्म्यसम्बन्धः अस्ति। लक्षणे व्याकरणम् इति वदन् भाष्यकारः अपि लक्ष्यम् एतत् उभयसमुदितमेव व्याकरणं भवति। लक्षणं च सूत्रं, लक्ष्यं च प्रयोगाः भवन्ति। एवं च व्याकरणस्य प्रयोगस्थलं तावत् काव्यं भवति, साहित्यं भवति। अतः कश्चन यदि सम्यक् व्याकरणं पठति, तत्रत्यान् विषयान् सम्यक् गर्भस्थीकरोति, तदानीमेव सम्यक् काव्यं रचयितुं शक्नोति। यतो हि कुत्र कः प्रयोगः कर्तव्यः, कथंकारं प्रत्ययानां प्रयोगः कर्तव्यः, कथंकारं यङ् लुगन्तानां प्रयोगः कर्तव्यः, सन्नन्तप्रयोगः कथं कर्तव्यः इति एतत् सर्वं यदा कश्चित् व्याकरणम् अधीत्य काव्यं रचयति, तदानीमेव तस्य काव्ये इतोपि सौष्ठवं समायाति। तस्मात् साहित्ये व्याकरणस्य अनिवार्यता तु नूनमेव वर्तते एव। कश्चित् साहित्यिकः व्याकरणम् अधीते चेत् एव सम्यक् काव्यं रचयितुं शक्नोति। कश्चित् वैयाकरणोपि तथैव, यदि शास्त्रम् अधीत्य सम्यक् काव्यं रचयति चेत् तदानीमेव उदाहरणानां सम्यक् प्रयोगं कर्तुं सः शक्नुयात्। अतः अनयोः सम्यक् तादात्म्यसम्बन्धः एव अस्ति इति वक्तुं शक्यते। भवता तु श्लोकाः अपि रचिताः स्युः मन्ये तयोः सम्बन्धं द्योतयितुं। तर्हि तत्र विशिष्टं किमपि उदाहरणभूतं श्लोकं कमपि? एवं मम तद्दिशे इदानीमपि प्रयत्नः वरीवर्ति। अग्रेपि श्रमः भविष्यत्येव।
अग्रे कौमुदी कुतूहलमिति कश्चन ग्रन्थः मया रच्यमानः अस्ति। यथा कौमुदीस्थ उदाहरणानि स्वीकृत्य इदानीन्तनपरिस्थितिं सामाजिकीं परिस्थितिम् आश्रित्य तत्र बहवः श्लोकाः अस्माभिः रचिताः। तत्र यथा समासप्रकरणे केशा केशी दण्डा दण्डी मुष्टि मुष्टि इति एतादृशाः प्रयोगाः सन्ति। तेषाम् उदाहरणानां काव्यकथङ्कारं प्रयोगः स्यादिति कश्चन श्लोकः अस्माभिः रचितः अहङ्कारशतकम् इति कस्मिंश्चित् ग्रन्थे। एवं स्वकीये एव ग्रन्थे स आद्यं शतकम् इति वक्तुं शक्नोमि मम। इतः प्रायशः दशभ्यः वर्षात् प्रागेव शतकं रचितम् आसीत्, PhD करणवेलायामेव। क्वचित् केशा केशी क्वचिदपि च वाचा प्रहरते क्वचित् दण्डा दण्डी क्वचिदपि च जैम्यं वितनुते क्वचित् मुष्टि मुष्टि क्वचिदपि च धूर्तो विकृणुते। एषा सामाजिकी स्थितिः तत्र वर्ण्यते। एतादृशी स्थितिः इदानीं समाजे वर्तते। तथा जनानाम् अहमहमिकायां विहरते इति सर्वेपि जनाः इदानीम् अहमहमिकायां विहरन्ति। अतः एतादृशी स्थितिः अस्ति। अतः साक्षात् कौमुद्यादिषु यानि उदाहरणानि तत्र उपन्यस्तानि सन्ति तत् काव्यकथङ्कारं प्रयोगः स्यादिति अयं कश्चन इदं किञ्चित् उपलक्षणमात्रमेव। अस्तु, तत्र विशिष्टाः शब्दप्रयोगाः नाम कथं केवलं सिद्धिः एव शिक्ष्यते अस्माभिः ये वैयाकरणं भवितुं तत्र इच्छन्ति। अस्तु, अहं तावत् ज्ञातुकामः यत् प्रियतद्धिताः दाक्षिणात्याः इति तत्र भणितिः अस्ति, प्रसिद्धिः अस्ति। वस्तुतः भवान् तु तत्र दक्षिणप्रदेशे अपि तत्र भारते तत्र अधीतवान् पूर्वं। कथमिव साम्प्रतम् इदानीं BHU इत्यत्र आगतवान्, इदानीम् अत्र पाठयति। तर्हि ईदृशम् अनुभवविशेषं संयोज्य यत् वस्तुतः संस्कृते क्षेत्रीयत्वं किमपि कथमपि नास्ति, तथापि प्रियतद्धिता दाक्षिणात्याः इत्यादीनां कथं वचनप्रसिद्धिः? एवमेव। वस्तुतः संस्कृतं तु सार्वजनीना इयं भाषा अस्ति, सार्वत्रिकी इयं भाषा वर्तते एव। तथापि तत्तत् प्रदेशेषु तत्तत् प्रत्ययान्तानां प्रयोगाणां तथा सौविध्यं दृश्यते। तथा भाष्ये तावत् पस्पशाह्निके तावत् लौकिकेषु वैदिकेषु इति यदा वार्तिककृता उक्तं तदा लोके वेदे च इति वक्तव्ये पुनः लौकिकेषु वैदिकेषु इति किमर्थं तद्धितान्तम् उपयुज्यते इति प्रश्ने कृते सति प्रियतद्धिताः दाक्षिणात्याः इति वदन्ति। तत्र छायाटीकायां तावत् वदति अनेन अनुमातुं शक्यते वार्तिककारः दाक्षिणात्यः आसीत् इति। अतः तदेव बीजं यत् दक्षिणदेशे प्रायशः तद्धितान्तानां पदानां बहवो प्रयोगाः दृश्यन्ते। तद्धितान्तप्रयोगे सति भाषायां सौष्ठवं चारुत्वं च आयाति। यथा कश्चित् प्रयोगः अस्ति सौखशायनिकः। सुखशयनं यः पृच्छति, भवतां सुखशयनं जातं वा इति अहं पृष्टवान्, अतः अहं सौखशायनिकः न भवान् सौखशायनिकः। यः पृच्छति सः सौखशायनिकः। सौस्नातिकः सुस्नातं भवतः जातं वा इति यः पृच्छति सः पृष्टा एव सस्नातिकः। यः उत्तरे तस्य किं पदं तस्य सः तद्विषये पृच्छतौ इति तत्र वार्तिके अस्ति। यः पृष्टा तदर्थम् एतादृश। एवं च कथनस्य अयम् अभिप्रायः यत् तद्धिते तथा वैशिष्ट्यम् अस्ति यद् भाषायाः यत् चारुत्वम् अस्ति, भाषायाः यद् इतरासु भाषासु मन्ये एतादृशप्रयोगाः न दृश्येरन्, परन्तु संस्कृतभाषायां तथा विशेषतः तद्धिते तावत्। अतः तद्धितमूढाः वैयाकरणा इत्यपि भणितिः दृश्यते। यतोहि तद्धित अरण्यसदृशं भवति। तत्र अण् ठग् इत्यादीनां प्रत्ययानां बहुषु अर्थेषु ते प्रत्ययाः प्रयुज्यन्ते। अतः कुत्र कस्मिन् अर्थे अयं प्रत्ययः प्रयुक्तः इति कश्चित् सम्यक् यः व्याकरणम् अधीतवान् सः एव वक्तुं शक्नुयात्। अतएव राष्ट्रीय एवमेव राष्ट्रीय इत्यत्र संस्कृतज्ञः तावत् ह्रस्व इकारान्वितं पदं प्रयुञ्जते। तत्र हिन्द्यां तावत् राष्ट्रीय इति दीर्घ
तत्र कः विशेषः नाम तत्र घ प्रत्ययः भवति इत्यादि राष्ट्रपारावारात् घखौ इति सूत्रम् उपन्यस्य तत्र वैशिष्ट्यं प्रतिपादयन्ति वैयाकरणं। यद्यपि शब्दद्वयमेव साधयितुं शक्यं छ इति अधिकारेपि अस्ति इति कृत्वा छ प्रत्ययान्तमपि कर्तुं शक्नुमः, परन्तु यतोहि राष्ट्रशब्दः तत्र उपन्यस्तसूत्र अतः तत्र तथा नैर्भर्यं वैयाकरणां नैर्भर्यम् इकारयुक्तं पदं स्यादिति। अस्तु, बहु सम्यक्। वयस्य अत्र भवदीयवचनोपन्यासेन मन्ये अस्मदीयाः येऽपि दर्शकाः ते सर्वे प्रेरिताः भवेयुः यत् कथमिव संस्कृतस्य गौरवं भवादृशः युवा तत्र वर्धयन् अस्ति इति। तावत् पुनरपि अहम् अत्र भवते धन्यवादं समर्पयामि, नमश्च करोमि। अहमपि आनन्दम् अनुभवामि यद् भवादृशाः युवानः अत्र एतादृशकर्मणि निरताः सन्ति, संस्कृतप्रचारे प्रसारे च बद्धदीक्षाः सन्ति, तदर्थं भवतः गणाय च हार्दम् अभिनन्दनं, हार्दाः साधुवादाश्च वितन्यन्ते। संस्कृत भाषायाः वैशिष्ट्यप्रबोधकः ज्ञानसमन्वितः आसीत् संवादविशेषः एषः। सत्यं, साक्षात्कारस्य अनन्तरं साम्प्रतं सरामः सुमधुरस्वरसमन्वितां सङ्गीतप्रस्तुतिं प्रति। सङ्गीतप्रियाः दर्शकाः, भवन्तः सर्वे सङ्गीतनिर्झरिक्रमे सुमधुरं संस्कृतसङ्गीतं शृण्वन्तु, आनन्दं च अनुभवन्तु। विदिताखिलशास्त्रसुधा जलधे महितोपनिषत् कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं। करुणा वरुणालय पालय मां, भवसागर दुःखविदूनहृदं, रचयाखिलदर्शन तत्त्वविदं, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं। भवता जनता सुहिता भविता, निजबोध विचारण चारुमते, कलयेश्वर जीव विवेकविदं, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं। सुमधुरा प्रस्तुतिः संस्कृतश्रवणमात्रमेव आह्लादं जनयति। तत्रापि यदि सङ्गीतसंवलितं संस्कृतं स्यात् तर्हि आनन्दः द्विगुणितः जायते। सत्यमेव। तर्हि आनन्दम् अनुभवन्तः तत्र भवन्तः स्वप्रतिक्रियाः अत्र प्रदर्श्यमानेषु सङ्केतस्थलेषु अवश्यं प्रेषयन्तु। यतः भवतां प्रतिक्रियाभ्यः वयं सर्वदा भवामः प्रतीक्षारताः। दर्शकाः, अधुना आसन्ना अङ्कसमाप्तिवेला। अतः अङ्कसमाप्त्यनुमतिं प्रार्थयन्तः अत्रैव विरमामः नूतनस्य अङ्कस्य सज्जतायै। अग्रिमे सप्ताहे पुनः मेलिष्यामः। तावत् संस्कृतरसेन आप्लाविताः भवन्तु भवन्तः। नमो नमः। भव एव भवानिति मे नितरा, समजायतु चेतसि कौतुकिता, मम वारय मोहमहाजलधि, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं, भवशङ्कर देशिक मे शरणं।